कर्पूरेण प्रदीपितम् आराधिक्यमहं कुर्मे पश्य मे वरदो भव पश्य मे वरदो भव जलेन शीतलीकरणं पुष्पैः देवताभिवन्दनमात्माभिवन्दनं शुभात्माभिवन्दनमारोग्यार्थे आराधिक्यग्रहणं कथं पापं कथं दुःखं कथं दारिद्र्यमेव च आगताशुकसम्पत्तिपूर्णासन्तु मनोरथाः पुष्पैः देवताभिवन्दनम् कर्पूरेण प्रदीपितम् आराधिक्यमहं कुर्मे पश्य मे वरदो भव पश्य मे वरदो भव जलेन शीतलीकरणं पुष्पैः देवताभिवन्दनमात्माभिवन्दनं शुभात्माभिवन्दनमारोग्यार्थे आराधिक्यग्रहणं कथं पापं कथं दुःखं कथं दारिद्र्यमेव च आगताशुकसम्पत्तिपूर्णासन्तु मनोरथाः पुष्पैः देवताभिवन्दनम्